शूलमवज्यं शखरगमपुरुषमुपरं दक्षिणं विभन्तं नागमवासं च घन्तां जमरुपतैवां संवृतवामभागे नानालङ्कारदितां स्फटिकमणिनिभां पार्वतीशं भजामि पार्वतीशं भजामि पार्वतीशं भजामि सोमप्रकाश महादेव सर्वैश्वर्यविलाप अग्नेयादन्तरिक्षज्योतिः गुरुगुरुदीपदा सोमप्रकाश महादेव सर्वैश्वर्यविलाप अग्नेयादन्तरिक्षज्योतिः गुरुगुरुदीपदा सोमप्रकाश महादेव सर्वैश्वर्यविलाप अग्नेयादन्तरिक्षज्योतिः गुरुगुरुदीपदा प्रकाश महादेव सर्वज्ञातिमिराप अग्नेयादन्तरिं ज्योतिः भूयोपनिषदां सुप्रकाश महादेव सर्वज्ञातिमिराप अग्नेयादन्तरिं ज्योतिः भूयोपनिषदां सुप्रकाश महादेव सर्वज्ञातिमिराप अग्नेयादन्तरिं ज्योतिः भूयोपनिषदां सुप्रकाश महादेव सर्वज्ञातिमिराप अग्नेयादन्तरिं ज्योतिः भूयोपनिषदाम् ॐ ह्रां ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं भागेश्वरी तं ह्रीं ह्रौं कालिकारे तं ह्रीं ह्रौं मे शुभं कुरु तं ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं भागेश्वरी तं ह्रीं ह्रौं कालिकारे तं ह्रीं ह्रौं मे शुभं कुरु तं ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं भागेश्वरी तं ह्रीं ह्रौं कालिकारे तं ह्रीं ह्रौं मे शुभं कुरु तं ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं कालिकेश्वरी तं ह्रीं ह्रौं कालिकारे तं ह्रीं ह्रौं मे शुभं कुरु तं ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं कालिकेश्वरी तं ह्रीं ह्रौं कालिकारे तं ह्रीं ह्रौं मे शुभं कुरु तं ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं कालिकेश्वरी तं ह्रीं ह्रौं कालिकारे तं ह्रीं ह्रौं मे शुभं कुरु तं ह्रीं ह्रौं धर्गते पत्नी तं ह्रीं ह्रौं कालिकेश्वरी